जय श्री राम जय हनुमान संकट मोचन कृपाधान, जय श्री राम जय हनुमान संकट मोचन कृपाधान। एक उन्दे दुसार धबला या सुबह बिताया बिना बरदंडित कराया श्वेत पद्माष्टया ब्रह्माचु शंकरी श्यामां पातु सरस्वती भगवती निषेध। एक उन्दे दुसार धबला या सुबह बिताया बिना बरदंडित कराया श्वेत पद्माष्टया ब्रह्माचु शंकरी श्यामां पातु सरस्वती भगवती निषेधन। ओम श्री परमात्मा, ओम श्री परमात्मा, ओम श्री। जय हिंद जय भारत में आप सबका स्वागत है। मैं रामनेश आपसे निवेदन करता हूँ, चैनल को सब्सक्राइब करें, लाइक करें, शेयर करें। सत्य के साथ, सनातन के साथ, धर्म के साथ, विचार के साथ, बुद्धि के साथ, विश्वास के साथ, परंपरा के साथ, विरासत के साथ, अपनों के साथ, राष्ट्र के साथ, दुनिया के साथ, समुद्र के साथ, जल के साथ, वायु के साथ, अग्नि के साथ, आसमान के साथ, सूर्य के साथ, चंद्रमा के साथ, पर्यावरण के साथ, मानवता के साथ, दानवता को जो नष्ट करे उसके साथ, ज्ञान के साथ, विज्ञान के साथ, परंपरा के साथ, विरासत के साथ, संस्कृति के साथ, सभ्यता के साथ, संस्कार के साथ हम लोग खड़े थे, खड़े और खड़े रहेंगे। हम रहें या ना रहें, राष्ट्र रहनी चाहिए। हम रहें या ना रहें, सत्य रहनी चाहिए। हम रहें या ना रहें, सनातन रहनी चाहिए। हम रहें या ना रहें, धर्म रहनी चाहिए। संसार में धर्म एक था, एक ही और एक ही रहेगा। जो भी इस संसार में सत्य है वही सनातन है, जो सनातन है वही धर्म है। शुरू करते हैं आज हम लोग श्री दुर्गा सप्तशती पाठ का तृतीय अध्याय को पूर्ण करेंगे। संस्कृत में तृतीय अध्याय, सेनापतियों सहित महिषासुर का वध। ध्यानम। ओम उद्याग्नो सहस्रकान्तिमरुण क्षौमां शिरोमालिकां रक्तलिप्तं पयोधरां जपभटी विद्यां भीतिवरं हस्ताब्जे ददति त्रिनेन्द्रविलसद्ध्यात्र बिन्दक्ष्यं देवी बद्धहिमांसो रत्नमुकुटां वन्दे अरविन्दस्थितां। ऋषि ॐ ऋषिवाच। अनहन्यमानं तस्सैन्ये अवलोक्य महासुरः सेनानिरीक्षुरः कोपाद्यतो योधधूमाम्बिकां सा देवी सर्वनेशन वावर्षः सामेरसुरः यथा मेरुगिरे शृङ्गं तोयवर्षेण तोयदः तस्याच्छामि ततो देवी लील्येव सरोत्कारणः दधान दुर्गान् वारेण्य सन्ततिचैव वाजिनां चिच्छेदन धनुं सद्यो ध्वज ताचातिसमुच्छ्यातं विविद्यां चैव गात्रेषु छिन्द धन्यना मांसुगे चच्छिन्य धन्वां विरथो हतास्वो हतसारिथि अभ्यधावते ता देवी खण्डग चर्मधरो असुरः सिंहमाहत्य खण्डगेन तीक्ष्णधारेण मूर्धनि आधानः भुजेक्षेप्ये देवी मयेति वेगवान् तस्या खण्डगो भुजं प्राप्ति पलां निपनन्दन ततो जग्राहशूलं च कोपात् अरुणलोचनः चिक्षेप च तस्य भद्रकाल्यां महासुरः जाज्वल्यमानं तेजोभिरविविलम्बमिवाम्बरात् दृष्ट्वा तद् देवी शूलमुच्यते तद् शतधा तेन नीतं स च महासुरः हते तस्मिन् महाप्रिय महिष्यस्य चमुपतो आजगां गदारूढ चां रात्रिदशार्दनः सोऽपि शक्ति मुमोचाथ दिव्या अस्ताम्बिका दूतं हुङ्काराभिः हतां भूमौ पातयामांसि निष्प्रभां भग्नां शक्तिनिपतितां दृष्ट्वां क्रोधसमन्वितः चिक्षेपचामरशूलं वानोऽस्ततपि साञ्चिनतः ततः सिंहः सामुद्यपत्ति गज कुम्भान्तरे स्थितः बाहुयुद्धेन युद्धे तनोच्चेस्त्रिदशा हरिणा युध्यमानो ततस्तोतुं तस्य मान्यागार्हर्षितगतो युयुध्याते अतिशरवधो प्रहारेति दारुणे ततो वेगात् खामुद्यपत्ते निपत्ते च मृगारिणा करप्रहारेण शिरश्यामरस्य पृथग्व्यतम् औद्ग्रतरणे दिव्या शिराविचार्धिवृता दन्तमुष्टितिलेश्चैव करालस्य निपातितः देवी क्रुद्धा गदापातेश्य चूर्णयामांस चोद्धितं वासुकलं भिन्दिपालेन वानोऽस्ताम्रकं तथानकम् उग्रास्ते मुग्रव्रिय च तथैव च महाहनुं त्रिनेत्रा च सुत्रिशूलेन जधान परमेश्वरी विडालस्या सीना कायात्रपात्य यामांसुविशिरः दुर्धरं दुर्मुखं चौधि शरैर्नित्ये यं क्षयम्। एवं सञ्चीयमाने तुं स्वसैन्यमहामहिषासुरः माहिषेण स्वरूपेण त्रासयामांस तान् गणान् काञ्चित् तुल्यचुण्डप्रहारेण क्षौरक्षेपेरस्था परान् लाङ्गमुत अङ्गाश्चान्याश्च च विदारितान् वेगेन काञ्चित् परानन्ते भ्रमणेन च निःश्वास नेन्यान् पातयामांस भूतले निपात्ये प्रमथानि कामभ्यधावतः सो असुरः हन्तो महादेव्या कोपं चक्रे ततोऽम्बिका सोऽपि कोपान्यमहाप्रियः शून्यमहीतलः शृङ्गाभ्यां पर्वतानुज्यातिक्षेप च ननाद च वेगभ्रमण विशून्यामही तत्र व्ययते लाङ्गूलेनाहतः शाब्धि व्यालायामांस शर्वतः धृतशृङ्गविभिन्याश्च खण्डग ययुर्धना श्वासानिलास्था सतसो निपेधुनिर्धे सोऽचलाः इति क्रोधसमाध्यामात् मापत्यन्तो महासुरं दृष्ट्वा सा चण्डिका कोपं तदध्यात् तदा करोत्। सा क्षिप्त्वा तस्य वेपासु त्वं बबन्ध महाशुरं तत् याजमहिषं रूपं सोऽपि बद्ध्वा महामृधे ततः सिंहभवस्त्व भावतस्याम्बिके शिरः छिनति तावत् पुरुषः खण्डपाणिर्दिश्यत तत एवासु पुरुषं देवी चिच्छेदसायके तं खण्डगचर्मन् सार्धत्वसो अभुन्यमहागजः करेण च महासिंह च जगर्ष जगर्ज च करस्तस्तु करं देवी खण्डगेन निरत्कृत्यन्त ततो महासुरो भयो माहिषं वपुरास्थितः तथैव क्षोभयामांस त्रिलोक्यं अचराचरं ततः क्रुद्ध्वा जगन्यमाता चण्डिका पानमुत्तमं पपो पुनः पुनश्चैव जहासारुण्यलोचना नर्द चासुरः सोऽपि बलप्रिय मधोदधं विषाणभ्यो च चिक्षेप चण्डिका प्रति भूधरान् सा च तानि प्रतिहन्ति चूर्णयन्ति सरोत्करे उवाच त्वं मधोदित मृगरागाकुलाक्षरं दीप्योवाच गज गर्ज गर्ज क्षणमूढ मधोयात्व वाम्यहं मया त्वयि हते अत्रैव गर्जिष्यन्त्यायासु देवता। ऋषिवाच एवमुक्त्वा समुत्पत्ते सा आरूढा तमहासुरं पादेनाक्रम्य कण्ठे च शूलेन मताद्यत ततः सोऽपि पादा आक्रान्तस्तया निज मुखात्तः अर्धनिष्क्रान्ता इव सीददिव्या व्रियेण संवृता अर्धनिष्क्रान्ता एवासो युध्यमानो महासुर तया महाशिनी देव्या शिरस्त्वा निपातितः ततो हाहाकृतः सर्व दैत्यसेनी ननात तत् प्रहर्ष प्रहर्ष च परं जङ्गमुं सकला देवतागणाः तुष्टुवस्तु वस्तुसां पुरः देवी सह दिव्यैर्महर्षिभिः जगोर गन्धर्व पत्यो न नृतुशापस्ये रोगणाः। ॐ इति श्रीमार्कण्डेय पुराणे शर्वाणिके मन्वन्तरे देवी माहात्म्य महिषासुरवध नामे तृतीयोऽध्याय भाचित्री श्लोकः 43 एवं 44 एवमादि 217। इस प्रकार से तृतीय अध्याय पूर्ण हुआ। अब हम लोग चौथी अध्याय को पूर्ण करेंगे। इंद्रादि देवताओं द्वारा चौथा अध्याय इंद्रादि देवताओं द्वारा देवी स्तुति ध्यानम। ओम गालाभ्रामां कटाक्षेरिकुल भयदां मौली वर्धेन्दुरेखां शङ्खं चक्रं कृपाण त्रिशिखमपि करे रुद्र हन्ति त्रिनेत्रां सिंहस्कन्धाधिरूपा रूढा त्रिभुवन मलिलं तेजसा पूरयन्ति ध्यायेत् दुर्गा जयाख्यां त्रिदश परिवृता सेवितां सिद्धिकामोह। ॐ ऋषिवाच शक्रादयः सुरगणो निहत्ते अतिप्रिये तस्मिन् दुरात्मनि सुरा बले च देव्या तां दृष्ट्वा दुष्टुवो प्रणतेन शिरोधरसां वार्गिभिः प्रहर्षः पुलकोदगं चारुदेहा देव्यायया तत्मिदं जगदात्म्य निशेष देवगणा शक्ति समूर्मत्वा ताम्बिकां खिल देवमहर्षि पूज्यां भक्त्या नता स्म विदिधातु शुभानि साना यत्या प्रभावमतुलं भगवान् नन्दो ब्रह्मस्य च मे वक्तुमबलं च सा चण्डिका खिल जगत्परिपालनाय च भोगस्य मृतिकरोतु सा श्री स्वयं स्वकीर्तिना भवनेश्य लक्ष्मी पापात्मकृत्येद्यो हृदेषु बुधे हृदा सतां कुलजनप्रभावस्य लज्जां सा त्वं नतः अस्मत्परिपालाय देवी विश्वं किं वर्णायां तव आरोपमचित्यमेततः किं चाति बृहं सुरक्षकारी भूरिः किं चावेषु चारितानि तवाध भूतानि सर्वेषु देव्य सुर देवगणादिकेषु हेतुः समस्त जगतां त्रिगुणापि दोषे रणः ज्ञायसे हरिहरादिभिर्व्यापाराशर्वाश्र्याखिलमिदं जगदंसभूत मभ्याकृता हि परमा प्रकृतिस्त्वा माद्या यस्याः समस्तसुरता समुदीरेण तृप्तिं प्रयासि सकलेषु मखेषु देवी स्वाहा शिवेऽपि दुर्गणस्य च तृप्तिहेतुरुच्यारेवेश त्वमत एव जने स्वधा च या मुक्तिहेतुर्विचिन्यत्य महाव्रता त्वं मभ्यस्यसे शून्यते द्रियः यत् त्वावसारे मोक्षारिथि भीरमुनि भीर अस्ता समस्तदोषे रवित्यासि सा भगवती परमाहिं देवी सप्ताम्बिका सोऽभिमलर्घ यजोरुषां निधानं मुदगीर गीधर म्यपदपाठवतां नो साम्यनां देवी त्रयी भगवती भव भावनाय वार्ता च सर्वजगतां परमात्रिहन्त्री वेधासि देवी वेदिताखिल शास्त्रसारां दुर्गासि दुर्ग भवसागर नौरसङ्गा श्रीकैटभादि हृदे कृताधिवासा गौरी त्वमेव शशि मौली कृतप्रतिष्ठा एष्यत् हास हासमलं परिपूर्णचन्द्रं बिम्बाकारी कनकोतां कान्तिकान्तम् अत्यद्भुतं प्रहतुं वातरुषां तथापि वक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवी कोपितं भ्रिकुटिकरालमुच्यसाकसं हृतश्चियन्यसत्य प्राणा मोच महिषास्ता द्विचित्र केरजीप्यते हिं कोपितान्तकदर्शने देवी प्रसीद परमा भगवती भवाय सत्यो विनाशयसि कोपवरति गुणानि विख्यातमेत्य दधूनेव यद् अस्तमेत नैनीतं बलं सुविपुलं महिषासुरस्य ते समस्ता जनपदेषु धनानि तेषां तेषां यशांसि नौमि सीयत्तिदसि धर्मवर्ग धन्यास्त एव नृभिजात्मज भृत्यदारा येषां सदाम्यो यदा भगवती प्रसन्ना धर्म्यादि धर्माणि देवी सकलानि सदैव कर्माण्यत्यादितः प्रतिदिनं शोकृति करोति स्वर्ग प्रायति च ततो भगवती भवती प्रसादा लोकत्रये अपि फलदा ननु देवी तेन दुर्गे अस्मृता हर्षि भीतिं शेषजन्तयो स्वस्ते अस्मिता मतिः मति शुभां दादासि दारिद्र्यदुःख्य भयहारिणिका त्वदन्याः सर्वोपकारकारण्याय सदा आर्दे चित्राः एभिर्हते रजगदुपेति सुखं तथेते कुर्वन्तु नाम नरकाय चिराय पापं संग्राममृत्युं दिगगम्य दिवं प्रयान्तु मत्तवेशिनिन महितान् विनिर्हति देवी दुष्ट्वेव किं नो भगवती प्रकरोति भस्म सर्वासुर सुरानरीषु यत्। प्रहिणोषि शस्त्रं लोकान् प्रान्तो रिपवोऽपि किं शस्त्रपूता इत्यर्थं मतिर्भवति तेष्यमिति ते अतिसाध्वीखड्गप्रभानिकर विस्फोरणो नेस्थोऽग्रे शूलाग्रकान्तिनिमहेन दृशो असुरागणां यन्यागता विलयमसुमदीदुखण्डयोग्य आननन् तत्र विलोकयतां तदेतत् दुर्वृतवृतवृता शमनं तत्तो देवी शीलं रूपं तथेतदा विचिन्त्य मतुलम्यमन्ये बृहच्च हन्त्रे हृत्यदेव पराकर्माणां वैरिष्यामि प्रगति नैवेत्तया त्वयेथं केनो मपमा केनो पमा भवतु ते अर्ष्य पराकर्म्यरूपं च शत्रुभयकार्ये तिहारी कुत्र चित्रे कृपा समरष्ठिरुता च दृष्ट्वा त्वयि देवी वरमि भुवनत्रये अपि त्रैलोक्ये मे तदखिलं रिपूणाशनेन तात्रं त्वया समरमूर्धनि ते अपि हत्वा नीताः दिवं रिपुगणाः भयमप्यपास्तमस्ता कामुन्नमाद सुरारिभवं नमस्ते शूलेन पाहि नो देवी पाहि खण्डगेन चाम्बिके घण्टास्वनेन च नो पाहि चाप्यजानीहि स्वनेन च प्राच्यां रक्ष प्रतीक्षां च चण्डिके रक्ष चण्डिके ब्राह्मणेनां शूलस्य उतरस्यां तथेश्वरी सौम्यानि यानि रूपाणि त्रिलोक्ये विचरन्ति ते यानि चातर्यथ घोराणि ते रक्षा अस्मास्तथा वं खण्डगशूलगदा दीनि यानि चास्त्राणि ते अम्बिके कर पल्लवसङ्गिनि तेरसामान् रक्ष सर्वतः। ऋषिवाच एव सुता सुरे दिव्ये कुमुदेग्नि ते अर्जिता जगता धात्री तथा गन्धानुलेपेन भक्त्वा समस्तेर्त्रिभूपतिग्राहप्रसाद सोमुखी समस्तान् प्रणतान् सुरान् देव्या विकृत त्रिदशा सर्वे यद् अस्मातो अभिवाञ्छितं। दिव्यवाच वीर्यन्तो त्रिदशा सर्वे यद् अस्मात्यो। अभिवाचितं देवा उच्चु। भगवत्याः कृतं शर्वेणो किञ्चित् वशिष्यते यत्यः निहतं शत्रुरस्माकं महिषासुरः यदि चापि वरो देव्यस्त्वयास्माकं महेश्वरी सङ्गस्मृता त्वं नो शिष्येता परमापदं पश्यमर्त्य अस्तेरेऽम्बिके हस्तोष्यत्य मलानने तस्य भित्तिर्धि विभवेरे धन दाधारादि सम्पदां वृद्धेये अस्म प्रसन्ना त्वं भवेथाः सर्वदाम्बिके। ऋषिवाच इति प्रसादिता देवीर्जगत्रो अर्थे तथा तथा आत्मनः यथेत्युक्त्वा भद्रकाली बभूवान्तृहित निपः इत्येतत् कथितं भूप सम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्रयतिहितेरिणी पुनश्च गौरी देहात् सा समुद्भूता यथा भवत् वाध्याय दुष्ट दैत्यानां तथा शुम्भ निशुम्भयो रक्षाणाय च लोकानां देवानां पराकृणे यत् शृणु मया आख्यातं यथावत्यख याति ते। ह्रीं ॐ इति श्री मार्कण्डेय पुराणे शर्वाणिके मन्वन्तरे देवी महात्म्य शक्रादिस्तु चतुर्थोऽध्याय 5 अर्धश्लोकः तो श्लोका 35 एवं 42 एवं 259। इस प्रकार से हम लोग का ये पूर्ण हुआ। 5वीं अध्याय हम लोग शुरू करते हैं। पंचमो अध्याय देवताओं द्वारा देवी की स्तुति। चंड मुंड मुख से अंबिका के रूप की प्रशंसा सुनकर शुंभ का उनके पास दूत भेजना और दूत का निराश लौटना। विनियोग ओम अस्य श्री उत्तर चरित्रस्य रुद्र ऋषि महासरस्वती देवता अनुष्ठपः छंद भीमा शक्ति ब्राह्मरे बीजं सूर्यस्थ सामवेदे स्वरूपं महासरस्वती प्रत्यर्थे उत्तर चरित्र पाठे विनियोगः। ध्यानम् ओम ओम चंड ओम घंटा शूल हलानि शंख मुशले चक्रधनुषायां हस्ताब्जेर ददति धनान्तबिल सच्चितासुतुल्य प्रभां गौरी देह समुद्ध भावां त्रिजगतामा धारभूताः महा पूर्वामन्त्र सरस्वती मनुभजे शुंभ शुंभादिदैत्यार दिनीम ॐ क्लीं श्री ऋषिवाच। पुरा शुम्भनिशुम्भाभ्यां सुराभ्यां शचीपतेः त्रैलोक्ययज्ञभागस्य हता मदबलाश्रितां तत्तावेव श्रूयतां तत्त्वदधिकारं तथेन्दुं कौवीरमथ याम्यं च चक्राते वर्णस्य च तावे पवर्धि च चक्रतुं कर्म च ततो देवी विनिर्धूता भ्रष्टराजस्याः पराजिताः हताधिकारास्त्रिदशास्थाभ्यां सर्वे निराकृताः महासुराभ्यां तां देवी रङ्गस्मरन्त्य पराजितां तया अस्माकं वरो तत्तो यथा आप तत्सु अस्मृताखिलां भवतां नाशयिष्यामि तत्क्षणं परमापदम् इति कृत्वा मतिदेवा हेमवन्तु नागेश्वरं जगन्मृतस्ततो देवी विष्णुमाया प्रतुष्टुं। देव्युवाच नमो देवी महादेवी शिवाय सत्तं नमः। नमः प्रकृतिर्भद्राय नियताः अस्तां रौद्राय नमो नित्याय गौर्ये धात्राय नमो नमः। ज्योतिष्णाय चैन्द्रूपेण सुखाय च कल्याणाय पृन्तां वृद्ध्ये सिद्ध्ये प्रमो नमो नमः। नैषित्रे भ्रूवृतां लक्ष्मण्ये सर्वाण्ये ते नमो नमः। दुर्गायै दुर्गपारायै सारायै सर्वकारिण्ये ख्यात्ये तथे कृष्णायै धुर्मायै सततः नमः। अतिसौम्यातिरोताय नमो नमो जगत्कृष्णाय देव्ये कृत्ये नमो नमः। या देवी सर्वभूतेषु विस्मय सविता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूति चेतने विद्यते नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु रक्षारूपेण संहिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संहिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तृष्णारूपेण संहिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तरूपेण संहिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातरूपेण संहिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संहिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तरूपेण संहिता नमस्तस्यै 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 नमो नमः। या देवी सर्वधारूपेण संहिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तरूपेण संहिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संहिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु प्रतिरूपेण संहिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संहिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संहिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संहिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संहिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तरूपेण संहिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूत इन्द्राणि मध्यस्थानि भूतानां चाक्लेशया भूतेषु सत्तं तस्य व्याप्ति दिव्ये नमो नमः। चतुरुपन्ने या कर्त्य समेत व्याप्ते स्थितां जगत् नमस्तस्यै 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 नमो नमः। असुधासुरेः सर्वं भीष्टसंशयः तथा श्रीयुता करोति सा न सुविहित्री श्रीशुभानि भद्राणि व्यन्तु चाप्तया साम्प्रतं चौदतैत्यतापितो रश्माभिरिषा च सुरेर्नस्य या च स्मिता तत्र छन्नमेव हन्तु च सर्वापदो भक्ति विनिर्भूता ऋषिवाचिदी इति ऋषिवाच एव स्वअस्तवादियुक्तानां देवानां तत्र पार्वती अस्नातु मध्याययो ततो ध्यानव्यं निपनन्दन सावृदानि सुराणि राणि शुर्भो भो वधि अस्तु यतो अत्र का शरीरकोश तस्यास्या समुद्भूता प्रवृक्षिवा स्तोत्रममेतत् क्रियते शुम्भ दैत्यनिराकृते देवी समेत समरे शुम्भेन पराजिते शरीरकौशाल्यान् पार्वत्यानि श्याम्बिके कौशिकीति समस्तेषु ततो लोकेषु गीयते तस्य विनिर्गताया च कृष्ण भूत्या सापि पार्वती कालिकेतु समाख्याता हिमाचलकृताश्रया ततो अम्बिकां परं रूपं बिभ्राणां सुमनोहरं ददर्श चण्डो मुण्डश्च भूत्वा निशुम्भयो।